इ'नें पैंतरे आखदे, इ'नें पवित्रे आखदे न। चलो। बैठे। होर अग्गे बी ऐ। ओह्दे च चलदा रौह्ना मेरा। चलो बैठो बैठो। बोलिए श्री गणपति महाराज की जय। अपने पर जल का छिड़काव करना महाराज जी। ॐ अपवित्रा पवित्रो वा सर्वावस्थां गतो विभाय स्मरेत पुण्डरीकाक्षं सबाह्याभ्यन्तरा शुचिः। पुण्डरीकाक्षः पुनातो, पुण्डरीकाक्षः पुनातो। आचम्यः ॐ केशवाय नमः, ॐ नारायणाय नमः, माधवाय नमः। हस्तो प्रक्षाल्य शन्नो देवीरविषय आपो भवन्तु पीतये संजोरविसवन्तु नः। पवित्रीधारणम् ॐ पवित्रे स्थो वैष्णभ्यो सवितुर्भः प्रसभा उत्पुणा मच्छिद्रेण पवित्रेण सूर्यरश्मिभिः। तस्य ते पवित्रपते पवित्रपूतसहितकामः पुणे तचकेयम्। वेदमाता गायत्री स्मरणम्। ॐ बालं विद्यं तु गायत्रीं लोहितं चतुराननं रक्तं भरोदयोपेतमक्षसूत्रं करं तथा क्रमण्डलोदरं देवी हंसवाहिनि संसिदां ब्रह्माणि ब्रह्मदेवत्य ब्रह्मलोकनिवासिनि मन्त्रेणावाहये देवी मायन्ति सूर्यमण्डलात् वेदमाता गायत्र्यै नमः। वामहस्ते पीतसरसं गृहीत्वा सेती सरिया है संजू नींद चावल के दे दो इ'यां कर लो। ओम अवसरपन्तु ते भूता ये भूता भूमि संसिदा ये चात्र विघ्नकर्तारस्ते गच्छन्तु शिवाज्ञः। अवकरामन्तु भूतानि पिचाचा सर्वतो दिशं सर्वेषां विरोधेन पूजा कर्म समारभेत्। ओम पूर्वे प्राच्यै नमः, दक्षिणे वाच्यै नमः, पश्चिमे प्रतीच्यै नमः, उत्तरे उदीच्यै नमः, ऊर्ध्वे अंतरिक्षाय नमः, पूजा भूम्यै नमो नमः, शिरोपरि द्वारपालाय नमः। यं ब्रह्म वेदान्तिपितो वदन्ति परमं प्रधानं पुरुषं तदान्ये विश्वोद्गते कारणमीश्वरं भातसमे नमो विघ्न विनाशनाय। हस्तो प्रक्षाल्य अपने हत्थें गी जल दा छिट्टा करवाई लैना। अथ अंगन्यासः। ओमस्तराय फट् न सुरमे प्राणमस्तु अक्षिणोर्मे चक्षुरस्तु कर्णयोर्मे श्रोतमस्तु बाहो मे बलमस्तु ऊर्भो मे ओजस्तु अरिष्टानि अंगानि तनवा सन्तो अस्तराय फट। हस्तो प्रक्षाल्य विनियोगः। ओम पृथ्वीति मंत्रस्य विनियोग दियो संजू। ओम पृथ्वीति मंत्रस्य मेरु वृष्टिऋषिः सुतलं छन्दः कुर्मो देवता आसन पवित्र करणे विनियोगः। चार बारी जल का सिंचन करना, पृथ्वी माता का पूजन करना। प्राण पृथिव्यै नमः, आधार शक्तये नमः, पाद्रपाद्यं हस्त्यो अर्घ्यं मुखे आचमनीयं सर्वांगेषु स्नानीयं समर्पयामि। चावल फुल सौंगी दा दाना देना। एष गन्धः इमे अक्षता इमानि पुष्पाणि समर्पयामि। धूपो दीपश्च नैवेद्यं नवेदयामि। ओम पृथ्वी त्वया हृता लोका देवी त्वं विश्वनाधृता त्वं च धार्य मां देवी पवित्रं कुरु चासनं। प्राणपृथिव्यै आधारशक्तयै नमः। भूम्यं त्रिकोणमण्डल लिखित्वा चतुष्कोणमण्डल लिखित्वा ध्रुवाक्ष निधाय करम पात्र संस्थाप्य चावल फूल रख लेने, गरबा ऊपर रख लेना। गंगाजलेन परिपूर्य ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु। गंगाजलेन परिपूर्य गंगा जल पाने दे बाद एक साबुत फूल पाइड़ो। ओम औषधीः प्रदिमोद्भं पुषपतिः रसोवरी अश्वाइव सैद्भरिभिरुदः पारिष्णवाः। ओम कांडात् कांडात् परोहन्ति परुकः परुखस्परि एवानो दुर्भे प्रदनो सहस्रेण शतेन च। लौंग लाची सौंगी दा दाना पाइड़ो। यत्पुरुषेण हविखा देवा जगवतन्वता वसन्तोऽस्यासि दायं देक्ष्मैद्मः शरदवेः लांगं तांबूलं समर्पयामि। एक टुट्टे दा सिक्का पाइड़ो। ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य यातः पतिरीतयासीत् सदाधारविधविं द्यामुतेम कस्मिन् देवाय विखा विधेम। कृतपूयार्थं सद्गुणार्थं द्रव्यदक्षिणां समर्पयामि। सिक्का पाइड़ो। सज्जा हत्थ गड़वे कन्नै रखना। समस्त भारत वर्ष विच जिन्ने भी तीर्थ स्थान न उंदे अग्गें प्रार्थना करनी कि वाज रूप च आनियै इस कलश बिच आनियै समाहित होई जान। एह् जेह्ड़ा जल ऐ साढ़े वास्ते कल्याणकारी सिद्ध होवै, ऐसा मन च भाव करना। ओम तद्वायामि ब्रह्मणा वन्दमान शास्ते जजमानो हर्भिः अहेडमानो वरुणे हवोदर्शकुं समान आयुः प्रमोखिः। अस्मिन् कलशं साङ्गं सपरिवारं सायुधं शायतिकं वरुणम् आवाहयामि स्थापयामि। ओम मनो योत्रियुगतामाजस बृहस्पतिर्यज्ञमिमन्तनो तरिष्ठं जज्ञगुं समिमं ददातु। विश्वे देवा सह्यमादयन्तामो प्रतिष्ठ प्रतिष्ठ प्रतिष्ठः। गड़बे की मरे चार बारी जल दा सिंचन करना। ओम करम पात्राय नमः, कार्यपात्राय नमः, पाद्रपाद्यं हस्त्यो अर्घ्यं मुखे आचमनीयं सर्वांगेषु स्नानीयं समर्पयामि। वस्त्रम् ओम युवा सुवासः परिवीतयागाशोषयान् भवति जायमानः तन्धीरासः कवयोन्नयन्ति स्वाध्यो मनसा देवयन्तः। वस्त्र बनिए फिर टिक्का दियो महाराज जी होरें। ओम पूर्वे ऋग्वेदाय नमः, दक्षिणे यजुर्वेदाय नमः, पश्चिमे सामवेदाय नमः, उत्तरे अथर्ववेदाय नमः, चतुर्विधिवेदेभ्यो नमः। ओम त्वां गन्धर्वाय खनिस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोकदे सोमो राजा विद्वान् दक्षमादमुच्यत। ਗੰਧਮ ਸਮਰਪਿਆਮਿ। ਚਾਵਲ ਫੁੱਲ ਸੌਂਕੇ ਨਾਲ ਲਈਏ, ਗਰਭੇ ਦਾ ਕੋਲ ਰੱਖੀਨਾ। सर्वोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि। धूपो दीपश्च नैवेद्यं न वेदयामि अद प्रार्थयामि। नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपशहस्ताय जशासनाय जलादिनाथाय नमो नमस्ते। ओम अपांगपते बम वरुणाय नमः। महाराज जी, अपने पर जल का छिड़काव, सारी सामग्री पर जल का छिड़काव। ओम पुनन्तु मां देवजनः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि यात वेदः पुनेहि माम्। ओम अपवित्रा पवित्रो वा सर्वावस्थां गतोऽपि भाया स्मरेत पुण्डरीकाक्षं सवय्याभ्यन्तरा शुचिः पुण्डरीकाक्षः पुनातो। मस्तकोपरि गन्धलेपः। ॐ त्वां गन्धर्वाय खनिस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान् दक्षमादमुच्यत। गन्धं समर्पयामि। अथ सूर्य चन्द्रमार्गदानम्। ॐ इमं देवा सपत्नकुं सुवध्वं महते क्षत्राय महते ज्येष्ठाय महते जानराज इन्द्रसेन्द्रियाय इमम मुखे पुत्रम मुखे पुत्रमसै विषये कवोमि राजा सोमोऽस्माकं ब्रह्मणानागुं राजा। ॐ चन्द्रमसै नमः, कर्मसाक्षिणे नमो नमः। ओम प्रत्यक्ष देवाय नमः। चार बारी जल सिंचन करीना। पाद्रपाद्यं हस्त्योर्घ्यं मुखे आचमनीयं सर्वांगेषु स्नानीयं समर्पयामि। एष गन्धाय मे अक्षताय महानि पुष्पाणि समर्पयामि। धूपो दीपश्च नैवेद्यं न भेदयामि प्रार्थयामि। ओम इमं देवा सपत्नकुं सुवध्वं महते क्षत्राय महते ज्येष्ठाय महते जानराजा इन्द्रसेन्द्रियाय इमम मुखे पुत्रम मुखे पुत्रमसै विषये कवोमि राजा सोमोऽस्माकं ब्रह्मणा नागुं राजा। ओम चंद्रमसै नमः, कर्मसाक्षिणे नमो नमः। प्रार्थनमस्कारं समर्पयामि। वनस्पति धूपाय नमः। तूफे दा पूजन करना। ओम वनस्पति धूपाय नमः। पाद्रपाद्यं हस्त्योर्घ्यं मुखे आचमनीयं सर्वांगेषु स्नानीयं समर्पयामि। एष गन्धाय मे अक्षताय माणि पुष्पाणि समर्पयामि। धूपो दीपश्च नैवेद्यं न भेदयामि अथ प्रार्थयामि। ओम वासना वासुदेवस्य वासना वासुदेवस्य वासन भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेवाय नमोऽस्तु ते। वनस्पति धूपाय नमः। ओम घृतवर्तिके नमः। ज्योति जगाई लो पहले। ਹਾਂਜੀ। ਉਹ ਲੱਗੇ ਦੇ ਨਾ ਕਰੀ ਨਾ ਹੋਣਾ ਸੈਟ। हाँ, ज्योति का पूजन करना महाराज जी। ओम घृतवर्तिकाय नमः। पाद्रपाद्यं हस्त्योर्घ्यं मुखे आचमनीयं सर्वांगेषु स्नानीयं समर्पयामि। सकलोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। धूपो दीपश्च नैवेद्यं न भेदयामि अद प्रार्थयामि। ओम जयति मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वधा नमोस्तुते भगवत्यै नमः घृतज्योत्यै नमः। ओम रक्षा दीपाय नमः। दिए की प्रणाम करना भगवान शंकर दिए नेत्र दा ध्यान करिए। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। ओम रक्षा दीपाय नमः। प्रार्थना नमस्कारं समर्पयामि। उपरांत है कुल देवता स्मरणम। अपने कुल देवता की प्रणाम करना महाराज जी। ओम कुलानां शुभदा शांता सर्वदा कुलवर्धनम आयुर्बलं यशो देहि कुलदेव नमोस्तुते। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। ज्ञानमूलं गुरुर्मूर्ति पूजामूलं गुरुपदं मंत्रमूलं गुरुर्वाक्य मूलं गुरुकृपा आखण्डमण्डलाकारं व्यावतं येन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। श्रीगुरुचरणकमलेभ्यो नमः। भगवान शंकर की प्रणाम करीना। ॐ ध्याय नित्यं महेशं रयितगिरिनिभं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं प्रशविकपरा वेतिहस्तं प्रसन्नं पदमासीनं समन्तास्तु मम निगरे व्याघ्रकीर्तिं वसानं विश्वादिं विश्ववन्दयं निखिलभयहरं पञ्चवक्त्रं त्रिनेतरं प्रातःनमस्कारं समर्पयामि। आदसंकल्पः। हाँ जी, संकल्प दियो महाराज ने। जल दियो, चावल, फुल, एक सिक्का पाई लेना। ॐ जले विष्णु स्थले विष्णु विष्णु पर्वतमस्तके ज्वालामालकुले विष्णु सर्वविष्णुमयं जगत्। ॐ विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य अद्य श्रीब्राह्मणो द्वितीये प्रहरार्धे श्रीश्वेतवाराहकल्पे वैवस्मन्मन्त्रे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे इयं भूदीपे भारतवर्षे भारतखण्डे पंजाब क्षेत्रांतर्गतः रुद्रनामणि संवत्सरे सूर्यदक्षिणायने वर्षा ऋतुः श्रावणमासे शुक्लपक्षे द्वादश्यायं सुपुण्यं तिथो मंदवासनमितायां ज्येष्ठा शुभनक्षत्रे ऐन्द्रे शुभयोगे भव शुभकरणे वृश्चिक राशिस्थे चंद्रे कर्क राशिस्थे सूर्य कर्क राशिस्थे देवगुरु बृहस्पति यथा यथा राशि स्थान सस्येषु ग्रह गुण गण विशेषण विशिष्टायं सुपुण्यं तिथो एकादश्यायं सुपुण्यं तिथो एकादश्यायं सुपुण्यं तिथो वासनमितायं मंदवासनमितायं अमुक गोत्रः वत्स गोत्रोत्पन्नो कोहम महंत श्री जोगेंद्र शास्त्री वर्यायाम भरद्वाज गोत्रोत्पन्नो कोहम शुभ नामो कोहम सुभाष चंद्र सुभाष सिंह तस्य धर्मपत्नी सहितोहम सा परिवार सहितोहम सा कुटुंब सहितोहम श्रुति स्मृति प्राणोक्त फल प्राप्त्यर्थम च श्रुति स्मृति प्राणोक्त फल प्राप्त्यर्थम ऐश्वर वृद्ध्यार्थम अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्मी चिरकाल संरक्षणार्थम सकल मन इप्सित कामना सिद्ध्यर्थम लोके सभायां रायद्वारे व्यापारे वा सर्वत्र जश विजय लाभादि प्राप्त्यर्थम जन्मनि जन्मांतरे वा सकल दुरित तापोनार्थम सर्वस्य सपुत्रस्य बान्धवस्य अखिल कुटुंब सहितस्य समस्त व्याधि जरा पीड़ा मृत्यु परिहार द्वारा आयु आरोग्य ऐश्वर आवृद्ध्यर्थम जन्म कुंडल्यायम वर्ष कुंडल्यायम गोत्र कुंडल्यायम दशा पर्यंत्र दशा सूक्ष्म दशा दोष निरक्षणार्थम च अद्य दिने कृतस्य कर्मणः पार्थेश्वर पूजन कर्मता सांगता सिद्ध्यर्थम तत्रादो निर्विघ्नता कार्य सिद्ध्यर्थम गणेशंबिकानाम पूजनम षोडशमातृकानाम पूजनम पंचोंकार देवतानाम पूजनम पंचोंकार देवतानाम पूजनम पंचगणानाम पूजनम पार्थेश्वर शिवलिंग पूजनम षोडशोपचार विधिनाम पूजनम कर्मता सांगता सिद्ध्यर्थम च गणेशंबिका स्वस्ति वाचन पूर्वकम त्वहं कर्म करिष्ये। ओम जज्जाग्रतो दूरमुदैति दैवं तदु सप्तस्य तथैवैति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। वामहस्ते अक्षत पुष्पं गृहीत्वा चावल फुल ले लेने, भगवान दा स्मरण करना। ओम श्री गणेशाय नमः इस मंत्र दा जप करना। ओम ओम हरि ओम स्वस्ति न इंद्रो वृद्धशवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यं पयोखदिषु पयो दिव्यन्तरिक्षे पयोदाः वयस्पतिः प्रदिशः सन्तु मयं विष्णोरटाटमसि विष्णोः सन्वत्रेस्तो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। अग्निर्देवता भातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतिन्द्रो देवता वरुणो देवता द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोक्षधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि विश्वानि देव सवितुर्दुरितानि परासुभा यद्भद्रन्तन्न आसुभा इमा रुद्राय तवसेकप्रधिनेशयद्वीराय प्रवरा महेमतिः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं एतन्ते देव सवितुर्यज्ञं प्राहुर्बृहस्पतये ब्रह्मणे तेन जज्ञमवतेन जज्ञपतिं तेन मनो योऽत्र मा यस्य बृहस्पतिर्यज्ञमिमन्तनोतरिष्टं जज्ञगुंसमिमं ददातु विश्वे देवा सह्यमादयन्तामो प्रतिष्ठ एकवे प्रतिष्ठानाम यज्ञो यत्रे तेन जघ्नेन जयन्तेन सर्वमेव प्रतिष्ठितं भवति। गणानन्त्वा गणपतिगुं हवामहे प्रियानन्त्वा प्रियपतिगुं हवामहे निधीनन्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा नमो गणेभ्यो गणपतिश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिश्च वो नमो नमो गृसेभ्यो गृसपतिश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। अम्बे अम्बिके अम्बालिके नमानयति कश्चन ससत्श्वकः सुभद्रिकां काम्पीलवासनिम्। ओं भ्रुवस्वग्निशम्बिकेभ्यो नमः। ध्यानार्थे वानार्थे अक्षतपुष्पाणिं समर्पयामि। भगवान गणेश मां भगवती पशोलिने। ओम मनो योऽत्र बृहस्पतिर्यज्ञमिमन्तनोऽन्तरिष्टं जगगुंसमिमं ददातु विश्वे देवा सह्यमादयन्तामो प्रतिष्ठ प्रतिष्ठ प्रतिष्ठ। चतुर्बालम जलम प्रक्षेपः। मतलब चार बारी जल का सिंचन करना। भगवान के चरणों का ध्यान करिए। हथें की अर्घ आचमन और स्नान। ओम एतावान् स महिमातो जाजश्च पूरुकः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं देवे त्रिपादोर्ध्वाउदित्पुरुकः पादोऽसेह भवत् पुनः ततो विक्रम विक्रामशासनानशने अवे ततोऽभिराडजायत विराजो अधिपूरुकः स जातो अतिरिचत पश्चात् भूमिमथो पुरः तस्माद् सर्वभूतः संभृतं बृहतायं मा पशोस्ताश्चक्रे वायुव्या नारण्या ग्रामश्च ये पाद्यम अर्घ्यम आचमनीयम स्नानीयम समर्पयामि। एक तंत्रेण मिलित पंचामृत स्नानीयम पंचामृत को दे दो। ओम दो लैपटॉप मेरा बंद है। हाँ शो करता पर मेरा बंद है। ओम पंचनद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पंचदासो देशे भवसरितः पंचामृतमयानीतं पयोदधिघृतं मधुशक्राय समायुक्तं स्नानार्थं प्रतिगृह्यताम्। ओम घं गणपतये नमः। एकतन्त्रेण मृतपञ्चामृत स्नानीयं समर्पयामि शुद्धोदकम्। ओम संशोधितं शेखरचारुवारी सुखानुकूले दुदकूलकेन तथा तवंगा हे विघ्नराज सम्मार्जामि पटुना पटेन। सम्मार्जामि पटुना पटेन शुद्धोदिजलस्नानीयं समर्पयामि। अङ्गप्रोक्षणं समर्पयामि। प्रान्ते वस्त्रम्। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्तायाश्विनाः श्वेताः श्वेताक्षो ऋणस्ते रुद्राय पशुपतये करणाय मा अविलुप्ता रुद्रा नमो रूपाः पारयन्याः। शुद्धोदिग्जलसलानीयं समर्पयामि। ਇਹ ਵਿਰਾਜਮਾਨ ਕਰਨਾ ਤੇ ਫਿਰ ਉਹ ਇੱਕ थाली च कराई लै, थाली च करी लो पूजा। एह् जेह्की है ना, जेह्दे गड़बा रक्खे दा ना महाराज होरें, एह्दे च रक्खी लो। ਫੁੱਲ ਵਾਸਨ ਵਾਸਨ। 8 ਪੌਣੇ ਨਹੀਂ ਨਾ, ਉਹ ਗਲਤੀ ਹੋਈ ਹੈ। 8 ਪੌਣੇ ਨਹੀਂ। हाँ, पर ये सब ਚੱਲਦਾ ਰਹਿੰਦਾ ਰਿਹਾ ਅੱਗੇ ਹੀ, ਉਹ ਗਲਤੀ ਹੋਈ ਜੀ। अब पापा दे। ਦੇ ਸੀ ਇਹ ਨਾ। ਓਮ ਨਮः ਸ਼ਿਵਾय। वो चैनल ला के देखो। आज ही चेंज कर दो। तो दूसरा इसमें भी तो हो सकता है। नहीं, आज ही चेंज कर दो। भैया, आपका कौन सा फोन है? भैया, आपका कौन सा फोन है? और पढ़ लो और सुन ले। हाँ। और थोड़ा बात नहीं हो गया। कुछ लाइव चला रहा था, नहीं वाला विश्वास। इत्थूं वस्त्रं, मूली दा वस्त्र दियो। ॐ युवा सुवासः परिवीतयागाशोषयान् भवति जायमानः तन्धीरासः कवयोन्नयन्ति स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। जल दा सिंचन करी ना महाराज जी। आचमनीयं जलं समर्पयामि। उपरान्ते यज्ञोपवीतम्। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापति सहजं पुरस्तात् आजुष्मघ्नं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतं ते आचमनीयं जलं समर्पयामि। जल सिंचन करीना। अथ गन्धः। ॐ त्वं गन्धर्वाय कनिस्त्वामिन्द्रस्त्वां बृहस्पतिः वामौखदे सोमो राजा विद्वान् क्षमादमुच्यत। गन्धं समर्पयामि। अक्षतानम्। ॐ अक्षन्नमि वदन्तहय प्रिया दोहत स्तोकत सवा नवो प्राणमिष्टयामति यो यानविन्द्रते हरियक्षतानिं समर्पयामि। पुष्पं च पुष्पमालाम्। ॐ ओषधीः प्रदिमोदध्वं पुषपतिः प्रसूवरीः अश्वा इव सैद्भरिभिरुदः पार्युष्णवाः। पुष्पं च पुष्पमालां समर्पयामि। दुर्भाङ्कुरानम्। ॐ काण्डात् काण्डात् परोहन्ते परुकः परुकस्परि एवानो दुर्भे व्रतनो सहस्रेण शतेन च। दुर्भाङ्कुरानं समर्पयामि। सुगन्धिं तेलम्। ॐ ऐरिवभोगेः पर्येति बाहुं जाया हेतिं परिपादमानः हस्तग्नो विश्वावयुनानि विद्वान् पुमान् पुमाकुं सम्परिपातु विश्वतः। सुगन्धिं तेलं समर्पयामि। सुगन्धिं द्रव्यं समर्पयामि। धूपं दीपं दर्शयामि। ॐ चन्द्रमा मनसो जातक्षुषोः सूर्यो अजायत श्रोत्राद्वादिक्षप्राणश्च मुखादग्निरजायत। धूपं दीपं दर्शयामि। हस्तो प्रक्षाल्य उपरान्तेन वेद्यम्। सोंगे दाने साइड। ओम नाभ्याय आसीत्। हाँ, देव चढ़ाओ। ॐ नाभ्यायासीदन्तरिक्षगुं चेष्णुर्द्योः समवर्तधा पृथिव्यं भौमृतिशः श्रोत्रा तथा लोकाम् अकल्पयन्। नैवेद्यं समर्पयामि। ग्रासमुद्रां प्रदर्शयं प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। आचमनीयं जलं समर्पयामि, ऋतुफलानि समर्पयामि, लाङ्गं ताम्बूलम्। ॐ यद्पुरुषेण विघातेवा यज्ञवदन्वदा वसन्तोऽस्यासीधायं रेक्ष्मायद्मः शरदवेः लाङ्गं ताम्बूलं समर्पयामि। कृतपूयार्थं सद्गुणार्थं द्रव्यदक्षिणां कृतदक्षिणलीचरायिनी। ॐ हिरण्यगर्भः समवर्तताग्रे भूतसयातः पतिरीतयासीत सदाधारविधविं ध्यामुतैमा कस्मिन् देवाय विखाविधिम्। कृतपूयार्थं सद्गुणार्थं द्रव्यदक्षिणां समर्पयामि, द्रव्यदक्षिणां समर्पयामि, आहार्तियं समर्पयामि। भगवान दी आरती करीनी, भगवान गणेश दी। ॐ इदगुं हविः प्रयाणनं मे सुदशभिरगुं सर्वगणगुं स्वस्ताये। आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनि अग्निः प्रजा बहुलां मे करोद्भन्नोपयोरेतु अस्मासु दत्त। गजानन गणपति दीन दयाल, आरती उतारूं तेरी गौरांजी के लाल, आरती उतारूं तेरी गौरांजी के लाल। लंबोदर चतुर्भुजा लीला तेरी न्यारी है, वक्रतुंड महाकाय मूसे की सवारी है, वक्रतुंड महाकाय मूसे की सवारी है। तेरे भक्त भर भर लाए लड्डुओं के थाल, आरती उतारूं तेरी गौरांजी के लाल, आरती उतारूं तेरी गौरांजी के लाल। रिद्धि सिद्धि पत्नी तेरी शुभ लाभ दो हैं सुत, तेरी पूजा करने वाला हो जाए पापों से मुक्त, तेरी पूजा करने वाला हो जाए पापों से मुक्त। शंख बाजे घंटा बाजे झांझरों की ताल, आरती उतारूं तेरी गौरांजी के लाल, आरती उतारूं तेरी गौरांजी के लाल। ब्रह्मा विष्णु रुद्र सबसे पहले पूजा तेरी है, कार्य सिद्ध हेतु तेरी कृपा भी जरूरी है, कार्य सिद्ध हेतु तेरी कृपा भी जरूरी है। बुद्धि के विदाता तुझे ध्याए संसार, आरती उतारूं तेरी गौरांजी के लाल, आरती उतारूं तेरी। हाँ माटी से बनाया माने माटी तेरी पूजा है, तेरे जैसा एक दंत और नहीं दूजा है, तेरे जैसा एक दंत और नहीं दूजा है। नंदी द्यावे मूषक द्यावे द्यावे संसार, आरती उतारूं तेरी गौरांजी के लाल, आरती उतारूं तेरी गौरांजी के लाल। गजानन गणपति दीन दयाल, आरती उतारूं तेरी गौरांजी के लाल, आरती उतारूं तेरी गौरांजी के लाल। आरतीयं जलेन शीतलीकरणं, देवाभिवंदनम आत्माभिवंदनम, हस्तो प्रक्षाल्य मंत्र पुष्पांजलि। हत्थीं जल दा सिंचन कर लेना। हस्तो प्रक्षाल्य मंत्र पुष्पांजलि। हरि ओम जग्नेन जज्ञमयन्त देवास्तानि धर्माणि प्रथमान्य सन्न्याते हनाकं महिमानः सायन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ सुवखाय विद्महे कमलमालाय धीमहि तन्नो घोरी प्रचोदयात्। नाना सुगंधि पुष्पाणि यथा कालो भवानि च पुष्पांजलिर्मया दत्तो गृहाणां परमेश्वर। मंत्रपुष्पांजलिं समर्पयामि। मानसिक तीन परिक्रमा कर लेनी भगवान दिया। ओम जय तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिनः रेखाकुं सहस्रयोजने वदन्फानि तन्मसि प्रदक्षिणां समर्पयामि। विशेषर्गः जलपाव चावल फूल सौंगी दा दाना लौंग लाची गंध। ओम रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक रक्षका भक्तानां वयं कर्ता त्राता भवभानवात्। द्विमातृकृपा सिन्धु क्षणमातृगज प्रभो। वरदस्त्वं वरं देहि वाञ्छितं वा तदार्थन अनेन सफल अर्घेण फलदुवस्तु सदा मम। गतं दुःखं गतं पापं गतं दारिद्र्यमेव च आगता सुख संपत्ति पुण्यो तव दर्शनम्। ओम गं गणपतये नमः। विशेषर्घ्यं समर्पयामि। जल मारे थल्ले छोड़ी दो और सारी सामग्री भगवान के चरने चढ़ाई दो। हथ जोड़िए प्रणाम करना भगवान की। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोधराय सकलाय जगद्विताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। जा श्री स्वयं स्वकृतिनां भवने सलक्ष्मी पापात्मनां कृतधयां हृदयेश बुद्धि श्रद्धा सदां कुलजनां प्रभवस्य लज्जा त्वां त्वां नतास्त्वपरिपालय देवि विश्वम्। वक्रतुण्ड महाकाय सूर्यकोटि समं प्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा। जल नहीं छोड़ी ना महाराज जी। अनेन कृतेन पूजनेन अनेन कृतेन पूजनेन गणेशम्बिकः यथा मिलितोपचारेण द्रव्येण समयानुसारेण प्रियन्तां न मम। सिक्के जल का छिड़काव करना महाराज। जल छोड़ी ना, जल छोड़ी ना। ओह्दे बाद षोडश मातृका दा ध्यान करना महाराज। चार बार चावल फुल्ल हत्थ च लेई लओ। षोडश मातृका गी प्रणाम करना। ब्रह्माणि कमलेन्दु सौम्य वदनं माहेश्वरी लीलया कौमारी रिपुदर्पनाशन करी चक्रायुधा वैष्णवी वाराही गणघोर कर कर मुखी चंद्री च वज्रायुधा चामुंडा गणनाथ रुद्र सहिता रक्षा करो मातृका। षोडश मातृकेभ्यो नमः। ध्यानार्थे पुष्पाणि समर्पयामि। हाथे चावल फुल लइयै पंचोमकार देवता की नमस्कार करना। ओम ब्रह्म देवी च गायत्री तथा गोवर्धनेश्वरा पृथ्वी यज्ञपतिश्चैव पंचोमकार नमाम्यहं। पंचोमकार देवताभ्यो नमः। ओह्दे बाद वरुण की प्रणाम करना, कलश की प्रणाम करना मानसिक रूप कन्नै। ओम नमो नमस्ते स्फटिक प्रभाय सुश्वेतहाराय सुमंगलाय सुभाषहस्ताय शासनाय जलादिनाथाय नमो नमस्ते। ओम अपांगपते भम वरुणाय नमः। प्रार्थना समर्पयामि। जल छिड़काव करना महाराज। अनेन कृतेन पूजनेन पंचोमकार देवता षोडश मातृका वरुण देवता संक्षिप्त रूपेण पूजनेन प्रियन्तां नमः। अस पंचगणानां पूजनम्। भगवान शंकर दे पंजे गणे दा ध्यान करना महाराज जी। हाथी चावल चावल रख लो। हाँ जी महाराज जी। हाँ सुपारी नहीं है, फुल रख लो संजू, एक एक फुल रख लो। सिंह तो नहीं वो चंडेश्वर है ना, वो लास्ट चीज कर लो। हाथी चावल फुल रखने ने, खब्बे हत्थ उप्पर रखो, सज्जे हत्थ कन्नै थोड़े थोड़े छोड़दे जाना। चावल फुल रख लो महाराज जी। ओम नंदीश्वराय नमः। ध्यानार्थे वानार्थे अक्षत पुष्पाणि समर्पयामि। ओम वीरभद्राय नमः आवाहयामि स्थापयामि। ओम कार्तिकेय नमः आवाहयामि स्थापयामि। ओम कुबेराय नमः आवाहयामि स्थापयामि। ओम कीर्तिमुखाय नमः आवाहयामि स्थापयामि। ओम सर्पेभ्यो नमः आवाहयामि स्थापयामि। ओम मनो योत्रियुगतामायस बृहस्पतिर्यज्ञमिमन्तनो तरिष्ठं जज्ञगुंसमिमं ददातु। विश्वे देवा सह्यमादयन्तामो प्रतिष्ठ प्रतिष्ठ प्रतिष्ठ। चार बारी जल का सिंचन करना महाराज जी। पादिरपाद्यम हस्त्यो अर्घ्यम मुखे आचमनीयम सर्वांगेषु स्नानीयम समर्पयामि। वस्त्रम ओम युवा सुवा सह परिवीतयागाशोषयान् भवति जायमानः तन्धीरा सह कवयोन्नयन्ति स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। वस्त्रान्ते तिलक दे लो, जल का सिंचन कर लेना महाराज जी। आचमनीयं जलं समर्पयामि, यज्ञोपवीतं समर्पयामि, आचमनीयं जलं समर्पयामि। अथ गन्धहां त्वां गन्धर्वाय खनिस्त्वा इन्द्रस्त्वां बृहस्पतिः त्वामोकदे सोमो राजा विद्वान् यक्षमादमुच्यत। गन्धं समर्पयामि, अक्षतानं समर्पयामि, पुष्पं च पुष्पमालाम्। को साबुत फुल लिए दे लो। ओम औषधीः प्रतिमोद्ध्वं वृषभतीः प्रसूवरीः यश्वाइव सहितभरि वीरुदः पार्युष्णवाः। पुष्पं च पुष्पमालां समर्पयामि। बिलपत्र दियो। ओम नमो बिल्भिने च कवृचिने च नमो भर्मिणे च भरुथिने च नमः। श्रुताय च सुसेनाय च नमो धुन्धुन्ध्याय च हनन्याय च। बिल्वत्राणिं समर्पयामि, दुर्भाङ्कुराणं समर्पयामि, धूपं दीपं दर्शयामि। ओम चंद्रमा मनसो जातक्षिशोः सोर्जो अयायत श्रोत्राध्वादिक्ष प्राणश्च मुखादग्निरजायत। धूपं दीपं दर्शयामि। हस्तो प्रक्षाल्य नैवेद्यम्। ओम नाभ्यायासीधन्तरिक्षगुं शेष्णोर्द्योः समवर्तध पदव्याम्भो मृतिशः श्रोत्रा तथा लोकाम् अकल्पायन्न। निवेदन नैवेद्यानिं समर्पयामि, ऋतुफलानिं समर्पयामि। ओम जाः फलिनिर्जाय फला पुष्पायाश्च पुष्पाणि बृहस्पति प्रतुस्तास्तानो मुञ्चन्त गुंहसः। ऋतुफलानिं समर्पयामि। एलाङ्गं ताम्बूलं यद्पुरुषेण हविखा देवाय वदन्वता वसन्तोऽस्यासीधायं रेक्ष्मैर्मः शरदवेः। एलाङ्गं ताम्बूलं समर्पयामि, एलाङ्गं ताम्बूलं समर्पयामि, द्रव्यदक्षिणां समर्पयामि, आहार्तीयं समर्पयामि, मंत्रपुष्पाञ्जलिः कुलफुल्ली चढ़ाने नाना सुगंधि पुष्पाणि यथा कालो। हांजी। ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य यातः पतिरीते आसीत् सदाधार विधविं द्यामुते मा कस्मिन् देवा यविखा विधिं कृतपूयार्थं द्रव्यदक्षिणां समर्पयामि। मंत्रपुष्पाञ्जलिः कुल्यफुल्ली चढ़ाने नाना सुगंधि पुष्पाणि यथा कालो भवानि च। पुष्पाञ्जलिर्मया दत्तो गृहाणां परमेश्वर। मंत्रपुष्पाञ्जलिं समर्पयामि। परिक्रमा कर लेनी है। ओम जे तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिनः ते खाकुं सहस्रयोजने भदन्भानि तमसि। प्रदक्षिणां समर्पयामि। अद प्रार्थयामि। प्रार्थना करें भगवान के आगे। ओम हरि ओम ओम आशुः शिशानो भृगवो न भीमो गणा गणः शोभनश्चरेघानीनां संक्रन्दनो निमिक एकवीरा शतकुं सेना आयुर्साकमिन्द्रः। ओम नंदीश्वराय नमः। प्रातः नमस्कारं समर्पयामि। वीरभद्र की प्रणाम करना। ओम भद्रं करणे विशृणुयाम देवा भद्रं पक्षै माक्षजयतराः स्थिरैरङ्गै सुष्ठुवाग्गुं सस्तनो दिव्यशे वाहिते वाहितं जदायुः। वीरभद्राय नमः। प्रातः नमस्कारं समर्पयामि। ओह्दे बाद कार्तिकेय की प्रणाम करना। ओम यत्र बाणाः संपतन्ति कुमारा विशिखा इव तन्न इंद्रो बृहस्पतिरदितिः शर्म यशतो विश्वाहा शर्म यशतो। कुबेर की प्रणाम करना। ओम भयगुं सोम व्रते तन तव मनस्तनोतु विव्रतः प्रजावन्तः सचेमहि। ओम कुबेराय नमः। कीर्तिमुखी प्रणाम करना महाराज जी। ओम ओजश्च मे सहस म आत्मा च मे तनुश्च मे शर्म च मे भर्म च मे प्राणि च मे स्तेनि च मे परोगुहि च मे शरीराणि च मे आजुश्च मे जराश्च मे जघ्नेन कल्पन्तां। सर्प की प्रणाम करना। ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनो जे अंतरिक्षे जेति विदेभ्यः सर्पेभ्यो नमः। प्रातः नमस्कारं समर्पयामि। जल लई छोड़ी ना महाराज जी। अनेन कृतेन पूजनेन नंदीश्वर पंचगणानां संक्षिप्त रूपेण पूजनेन प्रियन्तां नमः। अथ पार्थेश्वर पूजनम। जल ले लो इत्थे महाराज जी। अथ विनियोगः, विनियोग करना महाराज जी। चलना चावल फूल पाएगा थोड़ा। ओम अस्य श्री प्राण प्रतिष्ठा मंत्रस्य ब्रह्मा विष्णु महेश्वर ऋषयः ऋग्यजुः साम छन्दासि क्रियामय बपो प्राणख्य देवता आम बीजं ह्रीं शक्तिं क्रोम कीलिकं देव प्राण प्रतिष्ठापने विनियोगः। जल छोड़ लो महाराज थोड़ा। हाँ जी महाराज, हाँ ਇਹਦੇ ਵਿੱਚ ਛੋੜ ਲਓ। मेरे फुल लेइए मूर्ति की स्पर्श करना। ओम ब्रह्मा विष्णु रुद्र ऋषयः ऋषिभ्यो नमः। शीर्षे सिरदा ध्यान करिए। ऋग्यजुः साम छंदेभ्यो नमः। मुखे मुख दा ध्यान करिए। प्राणख्य देवताय नमः। हृदय हृदय दा ध्यान करिए। आम बीजम नमः। गुइये इयां बैक साइड फुल दा स्पर्श करिए थल्ले छोड़ी ओड़ना। हत्थें जल दा सिंचन कर लैना। एह् नमां फुल्ल लेई लैना। ਇਹਦੇ ਵਿੱਚ ਹੀ हाँ छोड़ी ओड़ो बिच महाराज जी। ओम ह्रीं शक्तये नमः। पादयो पैरें दा ध्यान करिए फुल्लें गी स्पर्श करिए फुल्ल छोड़ी ओड़ना। फिर नमां फुल्ल लेई लैना। क्रों कीलिकाय नमः। सर्वांगेषु। हाँ, सारे अंगें दा ध्यान करिए महाराज, स्पर्श करो फुल्लें गी। फिर एक फुल्ल लैना, भगवान दा ध्यान करिए ओम ओम दा उच्चारण करिए 16 बार टच करदे जाना। ओम ओम आं ह्रीं क्रों यं रं लं वं शं सं हं सः सोऽहं शिवस्य प्राणा इह प्राणः सोमस्य शिवस्य सोऽहं शिवस्य प्राणा इह प्राणः सोऽहं शिवस्य प्राणा इह प्राणः। दोबारा स्पर्श करना। ओम आं ह्रीं क्रों यं रं लं वं शं सं हं सः सोऽहं शिवस्य जीवा इह स्थितः सोऽहं शिवस्य जीवा इह स्थितः सोऽहं शिवस्य जीवा इह स्थितः। दोबारा स्पर्श करना एक बारी महाराज जी। और ओम आं ह्रीं क्रों यं रं लं वं शं सं हं सः सोऽहं शिवस्य सर्व इंद्रियाणि वाक् मन चक्षु श्रोत्र ग्रहण जिह्वा पाणि पादयो स्थानि इहागत्या सुखं चिरं तिष्ठन्तु स्वाहा सुखं चिरं तिष्ठन्तु स्वाहा सुखं चिरं तिष्ठन्तु स्वाहा। छोड़ी लो महाराज फुल थल्लै थोड़े चावल लेइयै छोड़ने। ओम स्वामिनं सर्वं जगन्नाथं जावत् पूजावसानकं तावत् त्वं प्रीतिभावेन लिंगेस्मिन् सान्निध्यं कुरु सान्निध्यं कुरु। नीचे करिए हाथ रखो। मनो त्रियुगतामाय स बृहस्पतिर्यज्ञभिमन्तनो तरिष्ठं जगगुं समिमं ददातु विश्वे देवा सह्यमादयन्तामो प्रतिष्ठ प्रतिष्ठ प्रतिष्ठ। भूमि की प्रणाम करी ना महाराज। सर्वधारे धरे देवी त्वम रूपम मृत्तिकामिमां ग्रहीष्यामि प्रसन्नातं लिंगार्थं भव सौप्रभे। ओम ह्रीं मृत्तिकाय नमः। ओम महेश्वराय नमः। अथ अंग न्यासः। फिर दोबारा महाराज जी अंग स्पर्श करना न्यास करने अपने कर लैने। मुड़िए जल ले लो। ओम अस्य श्री शिव पंचाक्षर मंत्रस्य वामदेव ऋषि अनुष्टुप छन्दः श्री सदाशिवो देवता आम बीजम बीजम नमः शक्ति शिवाय कीलकम मम साम सदाशिव प्रीत्यर्थे न्यासे पार्थिव लिंग पूजने यपे विनियोगः। जल छोड़ी दो। हाँ 16 बार अपने मन विच ओम नमः शिवाय दा उच्चारण करना। ओम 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 नमः शिवाय सांब सदा शिवाय नमः। चलो महाराज ध्यानम हाथ चावल फुल लैने भगवान शंकर का ध्यान करना। ॐ ध्याय नित्यं महेशं रैदकिरणिवं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं वृषभिगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तममनिगिरे व्याघ्रकीर्तिं वसानं विश्वाद्यं विश्ववन्दयं निखिलवयहरं पञ्चभक्तं त्रिनेतरं। ध्यानार्थे पुष्पाणिं समर्पयामि, अक्षतानिं समर्पयामि, बिलपत्राणिं समर्पयामि, बिलपत्राणिं समर्पयामि। उपरान्ते आसनार्थे बिलपत्राणिं समर्पयामि, आसनार्थे बिलपत्राणिं समर्पयामि। उपरान्ते पाद्यं भगवान दे चरणें दा ध्यान करियै जल लैना। ओम हरिः ओम। ओम नमस्ते रुद्रमन्यभवतोतैखवे नमः, बाहुभ्यामुतते नमः, भगवते सांब सदाशिवाय नमः। पाद्यं समर्पयामि। ओह्दे बाद चावल फुल पाई लो, अर्घ देना हत्थें दा। ॐ जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्भाषन्तमया गिरिशन्ताभिचाकशी। हस्तो अर्घ्यं समर्पयामि। आचमनीयम्, आचमन दा ध्यान करियै तीन बार जल छोड़ना। ओम अद्यवोचत दिवक्ता प्रथमो देभ्यो विकाहिं च सर्वञ्जं भयं सर्वाश्च यातु धान्यो दराचेः पराशुभ। भगवते सांब सदाशिवाय नमः। आचमनीयं जलं समर्पयामि। स्नानीयम्, ओम अद्यवोचत दिवक्ता प्रथमो देभ्यो विकाहिं च सर्वञ्जं भयं सर्वाश्च यातु धान्यो दराचेः पराशुभ। भगवते सांब सदाशिवाय नमः। स्नानीयं समर्पयामि। अथ पया स्नानम। ओह्दे बाद दुद्ध दा स्नान कराना। पंचामृत किट्ठा करा दे जां अलग अलग कराई लो, अगर अलग अलग है ना किट्ठा कर, ठीक। ओम पंचनदयः सरस्वतीमपियन्ति सरोतसः सरस्वती तु पंचदासोद्देशे भव सरित। पंचामृतमयानीतं पयोदधिघृतं मधु शक्राय समायुक्तं स्नानार्थं प्रतिगृह्यताम्। एकतन्त्रेण मिलित पंचामृत स्नानीयं समर्पयामि। शुद्धोदकम्, ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनाः श्वेताः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णायाम अविलुप्ता रुद्रा नमो रूपाः पारयन्याः। शुद्धोदक जल स्नानीयं समर्पयामि। गन्धोदकं, तिलक पाई लो। ॐ त्वां गन्धर्वाय खनिस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान् जक्षमादमुच्यत। गन्धं समर्पयामि। अक्षतान उपरान्ते गन्धोदक स्नानीयं समर्पयामि। महाअभिषेकः, सारे हत्थ लाई लैना। आओ ठाकरे दा कराई दो। आहो, कन्नै कन्नै गै कराई लैंदे ते शंकर भगवान दे कन्नै। हाँ जी बाबा जी। ओम हरिः ओम। पंचनदयः सरस्वतीमपि स्रोतसः सरस्वती तु पंचदासो देशे भव सरित। पंचामृतमयानीतं पयोदधिघृतं मधु शक्राय समायुक्तं स्नानार्थं प्रतिगृह्यताम्। पंचामृत स्नानीयं समर्पयामि। शुद्धोदकम्, ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्तयाश्विनाः श्वेतः श्वेताक्षो भ्याय नमो म्याय नमो नादेयादिभ्याय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय परजाय नमो दिवाय वल्लभाय नमो जगन्याय बुद्ध्याय नमः सोम्या प्रसजाय नमः शूराय च भवीदिनाय नमः शूराय च भवीदिने च नमो बिल्बिने च कवर्चिने च नमो वर्मिणे च वरदिने च नमः शिलासुसेनाय च नमो बिन्दुध्याय च हनन्याय च नमो नमो विष्णवे च विष्णवे च प्रमिषाय श्रीकङ्किने च कुतिमते च नमः तीक्ष्णे च आयुधिने च नमः स्वायुधासन्मने च नमः स्त्याय पत्याय च नमः काट्याय निप्याय च नमः कुल्याश्रस्याय नमो नद्याय नमो मेध्याय विद्युत्याय नमो वर्ख्याय च नमो वात्याय च रेक्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खवे च पशुपतये च नमो उग्राय च भीमाय च नमो गेवदाय दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो मुख्येभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च नमः वार्जाय च वार्जाय च नमः वदरणाय च उदरणाय च तीर्थ्याय च कुल्याय च नमः शुक्लाय भेन्याय च नमः श्रीगत्याय च पशुजाय च नमः किङ्गुशिलाशेन्याय च नमः कपनिपुरस्ते च नमः हिरण्याय च प्रथमाय च नमो वृद्ध्याय च गोष्ठाय च नमः तल्प्याय क्रीड्याय नमः निकेन्याय नमः काट्याय कृष्णाय नमः शुक्लाय नमः पाकुसभ्याय रस्याय नमो लोप्याय च लोप्याय नमो उर्भ्याय सुरभ्याय नमः परणाय च परिषदाय नमो गुरुमानाय च कृते नमः कितते प्रकितते नमः ईकुकृतुमस्तवो नमो नमः ग्रे ओ नमो नमो महागिरिकेभ्यो देवा गिरिकेभ्यो देवानागुरुदेभ्यो नमो वसन्तकेभ्यो नमो चन्दकेभ्यो नमः हन्तेभ्यः द्रापेयन्दस्पते द्रविणलोहिताः सम्प्रजानामेकां पशूनामामि मोचनः किञ्चन ममताय मारुधाय तपसे कवृदिनेशय धीराय प्रवरामहे मतिः यथा समसदिपते यदिपते विश्वं पुष्टं ग्रामे यस्मिन्ननातुरं जाते रुद्रशिवा तनोः शिवा विश्वाहा वेगजे शिवा ऋतुसवेगयितया नो मृडजीवसे परिणो रुद्रसहे त्रिविनुक्तो प्रणुक्ते रुद्रकायो विस्थिरामगवामि श्लोकमीड शोकायतनयाय मिडमीड शिवा तमा शिवो नः सुमना भव परमे वृक्षाय निधाय कृतिं वसानाचर पिनाकविवृदागिः विकृन्तविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोर्भवन्तु ताः सहस्रनि सहस्रशो हेतया तासामीशानो भगवः पराचीन भाकृतीय सङ्ख्याता सहस्राणि रुद्रादि भूम्यं ते काकुं सहस्रयोजने बदन् भानि तन्मसि यस्मिन् महान्तरान्तरिक्षे ते काकुं सहस्रयोजने बदन् भानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवाकुं रुद्रा उपश्रिताः ते काकुं सहस्रयोजने बदन् भानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वादः शमाचरः ते काकुं सहस्रयोजने बदन् भानि तन्मसि ये विशेषपिञ्जराय नीलग्रीवा विलोहिता ते काकुं सहस्रयोजने बदन् भानि तन्मसि जे भूतानामधिपतयो विशिखासः कवृदिनः ते काकुं सहस्रयोजने बदन् भानि तन्मसि ये पथरक्षैर्वृदायुधः ते काकुं सहस्रयोजने बदन् भानि तन्मसि जे तीर्थानि विचरन्ति शिखास्तानि कङ्किनः ते काकुं सहस्रयोजने बदन् भानि तन्मसि। जायतावन्त च भूयागुं शशिदोषावास्तिरे ते काकुं सहस्रयोजने वदन् भान्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेकम्बरगमिकभाः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रचीर्चीर्दशोद्धीर्चीर्दशोद्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते यं जिष्णो दश नो देष्टिदमेकाञ्चं भेदमः नमोऽस्तु तेभ्यो जे अन्तरिक्षे जेकम्बातैकवाः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रचीर्चीर्दशोद्धीर्चीर्दशोद्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते यं जिष्णो दश नो देष्टिदमेकाञ्चं भेदमः नमोऽस्तु तेभ्यो जे पृथिव्यां जे कामन्नमिगवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रचीर्चीर्दशोद्धीर्चीर्दशोद्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते यं जिनो दश नो देष्टितमेकाञ्चं भेदमः। हरिः ॐ मां त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मारुभारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मारुभारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मारुभारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात्। ॐ द्यौः शान्तिरन्तर्शकुं शान्तिपृथिवी शान्तिरापः शान्तिरोक्षधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सुशांतिर्भवतु। महाभिषेक स्नानियम समर्पयामि। मजे को बंद करिए सारा चढ़ाई लो। उपरांते वस्त्रम शुद्धि जल स्नान कराओ संजू भाई। ॐ शुद्धबालः सर्वजुधबालो मणिबालस्ताश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाय मा विलुप्ता रुद्रा नमो रूपाः पार्यन्याः। शुद्धोदिजलस्नानीयं समर्पयामि। नारायणाय नमः। शुद्धोदिजलस्नानीयं समर्पयामि। गंधोदिक स्नानीयं, थोड़ा तिलक दा स्नान कराई दो। ओम त्वां गंधर्वाय खनिस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोकदे सोमो राजा विद्वान् जक्षमादमुश्चत। गंधम समर्पयामि, गंधोदिक स्नानीयं समर्पयामि। ओह्दे बाद अगर भंग है थोड़ी भंग चढ़ाई नी। गंधोदिक स्नानीयं समर्पयामि। गंधोदिक स्नानान्ते, हाँ जी, हाँ, रस कड्ढी लैओ थोड़ा। शुद्धोदिक जल स्नानीयं समर्पयामि। उपरान्ते ओम विजयं धनुः कपर्दिनो विशल्यो भानवा उत अणेशन्नस्य जायकवा पुरसनिखं गदिः। ओम भगवते साम्ब सदाशिवाय नमः। पार्थेश्वराय नमः। विद्यास्नानीयं समर्पयामि। विद्यास्नानान्ते शुद्धोदिकजलस्नानीयं समर्पयामि। ते इत्थै नंदी नुंदी बी हैन, केह् नांऽ नीरज, इसी थोह्ड़ा शिवलिंग गी जा अग्गें करी लै थोह्ड़ा। तेनं गोपा अदृशन्नदृशन्नुदः यः सदिष्टो मृडयाति नः। भगवते साम्ब सदाशिवाय नमः। पार्थेश्वराय नमः। वस्त्रं समर्पयामि, उपवस्त्रान् समर्पयामि, आचमनीयं जलं समर्पयामि, जल छिट्टा कराई। आचमनीयं जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापते च सहजं पुरस्तात् आयुष्मग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुके अथो जयस्वानो हन्तेभ्यो करन् नमः। यज्ञोपवीतं समर्पयामि, आचमनीयं जलं समर्पयामि। अथ गन्धः तिलक लाना। ओम त्वां गन्धर्वाय खनिस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोकदे सोमो राजा विद्वान् जक्षमादमुश्चत। ओम प्रमुञ्चतन् वनस्तमुपयो रात्रोर्यं मायासते हस्तैकवः परादा भगवो भवा। पार्थेश्वराय नमः। गन्धं समर्पयामि। भस्मः भस्म लाइना। ओम सर्वपापहरं भस्म दिव्यज्योति समप्रभा सर्वसेवकरं पुण्यं गृहाणां परमेश्वर। भस्मं समर्पयामि। चावल चढ़ाइने। ओम अक्षण्णमीव दन्तः प्रिया दोखत स्तोकत सवा नवो प्राणमिष्टयामति यो यान विन्द्रते हरि अक्षतानिं समर्पयामि। पुष्पं च पुष्पमालां फुलमाला कोई साबुत फूल चढ़ाई दो। ओम औषधीः प्रतिमोदध्वं पुष्पतीः प्रसूवरि अश्वाय वसैद्वरि वीरुदः पार्युष्णवः। बिल पत्तर ले लाने महाराज जी, थोड़े बिल पत्तर चढ़ाने। ओम नमो बिल्विने च कवर्जिने च नमो भर्मिने च वरोधिने च नमः श्रुताय सुसेनाय च नमो धुन्धुल्याय च अनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिदायुधं त्रिजन्मपापसंहारं बिलपत्रं शिवार्पणं काशीवासनिवासश्च कालभैरं च दर्शनं कोटिकन्या महादानं बिलपत्रं शिवार्पणं दर्शनं बिलपत्रस्य स्पर्शनं पापनाशनं अघोरपापसङ्काशं बिलपत्रं शिवार्पणम् आखण्डबिलपत्रश्च पूजिते शिवशङ्करं कोटिकन्या महादानं बिलपत्रं शिवार्पणं गृहाणं बिलपत्राणि सपुष्पाणि महेश्वरा सुगन्धेनैव वाणीशं शिवत्वं कुसुमं प्रियं त्रिशाखे बिलपत्रे च आशिन्द्रे कोमले शुभे तं पूजां करिष्यामि गृहाणां परमेश्वर। श्रीवृक्षामृतं सम्भूतं शङ्करस्य सदा प्रियं पवित्रं ते प्रवक्ष्यामि बिलपत्रं सुरेश्वरं त्रिशाखे बिलपत्रेश्च कोमले च सुन्दरे त्वं पूजयामि विश्वेशं प्रसन्नो भव सर्वदा। अमृतोद्भव श्रीवृक्ष शङ्करस्य सदा प्रियं तत्ते शम्भु प्रवक्ष्यामि बिलपत्रं सुरेश्वर। भगवते साम्ब सदाशिवाय नमः। बिलपत्राणि समर्पयामि। अथ विनियोगः, विनियोग दे दो महाराज जी। ॐ अस्य श्री शिव अष्टोत्तर शतनाम मन्त्रस्य नारायण ऋषिः। अनुष्टुप् छन्दः श्री सदाशिवो देवता गौरी उमाशक्तिः श्री साम्ब सदाशिव प्रीतये अष्टोत्तरशतनाम्भिः बिलपत्र अर्चने विनियोगः शिव पूजने विनियोगः। हून महाराज जी भगवान शंकर दा 108 नां कन्नै भगवान शंकर गी बिलपत्र अर्पित करने, नमः दा उच्चारण सारें करना। जेल्लै महाराज जी चढ़ांदे जाङन, नमः दा उच्चारण करदे जाना सारें। ओम शिवाय, ओम महेशाय, ओम महेश्वराय, ओम शंभवे, ओम पिनाकिनये, ओम शशिशेखराय, ओम वामदेवाय, ओम विरूपाक्षाय, ओम काप्रदिनये, ओम नीललोहिताय, ओम शंकराय, ओम शूलपाणये, ओम खट्वांगिने, ओम विष्णुवल्लभाय, ओम शिपिविष्ठाय, ओम अंबिकानाथाय, ओम श्रीकंठाय, ओम भक्तवत्सलाय, ओम भवाय, ओम शर्वाय, ओम त्रिलोकेशाय, ओम शितिकंठाय, ओम शिवप्रियाय, ओम उग्राय, ओम कपालिने, ओम कुमारये, ओम अंधकासुरसूदनाय, ओम गंगाधराय, ओम ललाटाक्षाय, ओम कालकालाय, ओम कृपानिधये, ओम भीमाय, ओम परशुहस्ताय, ओम मृगपाणये, ओम जटाधराय, ओम कैलासवासिन्यै, ओम कवचिनये, ओम कठोराय, त्रिपुरांतकाय, वृषंकाय, वृक्षभारूढ़ाय, भस्मोद्विग्रहाय, सांप्रियाय, स्वरमयाय, त्रिमूर्तये, ओम अनीश्वराय, ओम सर्वज्ञाय, ओम परमात्मनये, ओम सोम सूर्यलोचनाय, ओम हविखे, ओम यज्ञमजाय, ओम सोमाय, ओम पंचवक्त्राय, ओम शिवाय, ओम विश्वेश्वराय, ओम वीरभद्राय, ओम गणनाथाय, ओम प्रजापतये, हिरण्यरेतसे, ओम दुर्धर्षाय, ओम गिरीशाय, ओम गिरीशाय, ओम अनघाय, ओम भुजंगभूषणाय, ओम भर्गाय, ओम गिरिधन्वनये, ओम गिरिप्रियाय, ओम कृतवाससे, ओम पुरारातये, ओम भगवतये, ओम प्रथमाधिपाय, ओम मृत्युंजयाय, ओम सूक्ष्म तन्वनये, ओम जगद्व्यापिने, ओम जगद्गुरवे, ओम व्योमकेशाय, महासेन जनकाय, ओम चारु विक्रमाय, ओम रुद्राय, भूतपतये, ओम स्थानवे, ओम अहर्बुदन्याय, ओम दिगंबराय, ओम अष्टमूर्तये, ओम अनेकात्मनये, ओम सात्विकाय, ओम शुद्ध विग्रहाय, ओम शाश्वताय, ओम खंडवर्षभे, ओम अजाय, ओम पाश विमोचकाय, ओम मृडाय, ओम पशुपतये, ओम देवाय, ओम महादेवाय, ओम भयाय, ओम हरये, ओम भगनेत्र विदये, ओम अव्यक्ताय, ओम दक्षाध्वजहराय, ओम हराय, ओम पुष्पदंत विदये, ओम अव्यग्राय, ओम सहस्राक्षाय, ओम सहस्रपदये, ओम अपवर्ग प्रदाय, ओम अनंताय, ओम तारकाय, ओम परमेश्वराय नमः। ओम नमः शिवाय, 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 ओम नमः शिवाय नमः। उपरांते दुर्भांकुरानम दुर्भा है, थोड़ी दुर्भा चलाए दो। ओम कांडात कांडात परो हन्ति परुगः परुगस्परि एवानो दुर्भे व्रतनो सहस्रेण शतेन च दुर्भांकुराणं समर्पयामि। शम्मिपत्राणिं समर्पयामि। तुलसीपद्मञ्जरीं समर्पयामि। सुगन्धिं द्रव्यम् ॐ अहिरिव भोगेः पर्येदिवम् है नहीं समझो। सुगंधी तेल है थोड़ा, ਉਹ ਚਮੇਲੀ ਦਾ ਤੇਲ ਹੈ ਸਾਈਡ। ओम हरिव भोगेः पर्येदिवां बाहुजाया हेतिं परिपादमानः स्तग्नो विश्वावयुनानि विद्वान् पुमान् पुमागुं सम्परिपातु विश्वतः। ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात्। सुगन्धिं तैलं समर्पयामि, धूपं दीपं दर्शयामि। ॐ तू ज्योतिरश्मि भगवान की। ओम हरि ओम। चंद्रमा मनसो जातक्षसोः सोर्जो अयायत श्रोत्राध्वादिक्षप्राणशमुखादग्निरजायत। ॐ जाते हेतिर्मेडुष्टमास्ते बभूवते धनुतया स्वान् विश्वक्षमया परिभुजा परिते तन्वनो हेतिरस्मा वृणुकुज्वलाथो जयकुतस्तवारेऽस्मिन् निदेहितं मा। धूपं दीपं दर्शयामि, हस्तो प्रक्षाल्य नैवेद्यं माम्। इक थाली च पाई लैनी सारा समान, एह् बी पाई लै, अक्क धतूरा, फल, नैवेद्य। इक बिल पत्तर पाई लै बिच। ॐ आवादत्या धनुष्टगुं सहस्राक्षते खुदे निशीर्षशल्याणां मुखा शिवो नः सुमना भव। ॐ नाभ्यायासीधन्तरिक्षगुं चेष्णोर्द्योः समवर्तधा पद्भ्यां भो मृदिशः श्रोत्रा तथा लोकाम् आकल्पायन्। शक्राखण्डखाद्यानि दधिशीर्घृतानि च आहारभक्ष्यभोज्यं च नैवेद्यं प्रतिगृह्यताम्। निवेदन्ते नैवेद्यानिं समर्पयामि। ग्रास मुद्रा दसनी महाराज जी। ओम प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। आचमनीयं जलं समर्पयामि। ऋतुफलानिं ओम जाहा फलिरीं जाय फला पुष्पायास पुष्पनि बृहस्पति प्रतुस्तास्तानो मुञ्चन्त गुंहसः। ऋतुफलानिं समर्पयामि। दतूरफलानिं समर्पयामि। धीरधैर्ये वृक्षार्थं धारितं परमेष्टिना दतूरकण्टकाकीर्णं गृहाणां परमेश्वर। दतूरफलानिं समर्पयामि। तांबूलं लौंग लाची देड़ो। यद्वोरुखेन ॐ नमस्त आयुधाय नातदाष्णवे उभाभ्यामुतते नमो बाहुभ्या तव धन्वने पार्थेश्वराय नमः। तांबूलं समर्पयामि। द्रव्य दक्षिणां समर्पयामि। ये दक्षिणा हत्थ लवाई लो महाराज हुंदा। ॐ दक्षिणा स्वर्ण सहिताय यथाशक्ति समर्पिताम् अनंतफलधामेन गृहाणां परमेश्वर। ॐ पार्थेश्वराय नमः। द्रव्य दक्षिणां समर्पयामि। आरतीयं समर्पयामि। हाँ जी। ਇਹ ਨਹੀਂ ਅਰਗ ਜਿਹੜਾ ਕੰਚਾ ਹੋਇਆ? ये पंचम चढ़ाई बैठे सारा। ਜਿਹੜਾ ਲਾਸਟ। मधुबर्क हाँ, चढ़ाई लो मधुबर्क। मधुबर्क दा ते है नहीं है। हाँ, स्पर्श करिए महाराज, रख लो थल्ले। ॐ इदगुं हविः प्रयणनं मे अस्तु दशभिरगुं सर्वगणगुं ससाये आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनि अग्निः प्रजा बहुलां मे करोद्भन्नो पयोरेतु अस्मासु धत। ॐ जय शिव ओंकारा, बोले हरे शिव ओंकारा, ब्रह्मा विष्णु सदा शिव, भोले भोलेनाथ महाशिव, हरे धांगे गोरा। ओम हर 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 महादेव शिव एकानन गुणानन पंचानन राजे, बोले पंचानन राजे, हंसासन गरुड़ासन, हंसासन गरुड़ासन रेखयासन साधे। ओम हर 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 महादेव शिव। दो भुज चार चतुर। दस भुज ते सोहे, बोले दस भुज अति सोहे। तीनों रूप निरखता, शंकर जी का रूप चमकता, त्रिभुवन जन मोहे। ओम हर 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 महादेव। शिव यक्ष माला भण माला रुंड माला धारी, बोले रुंड माला धारी। चंदन मृग मधुलेपन, केसर मृग मधुलेपन, भोले शशिधारी। ओम हरे हरे हर हर महादेव। शिव श्वेतांबर पीतांबर बांबर अंगे, बोले बागांबर अंगे। सनकादिक ब्रह्मादि, सनकादिक करुणादिक भूतादिक संगे। ओम हर हर शिव कर में शेष कमंड, चक्र त्रिशूल धरता, बोले चक्र त्रिशूल धरता। जग करता जग सुख करता दुख हरता, जग पालन करता। ओम हर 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 महादेव। शिव ब्रह्मा विष्णु सदा शिव, जानतय विवेका, बोले जानतय विवेका। प्रणवाक्षर के मध्य, ओम अक्षर के मध्य, यह तीनों एका। ओम हर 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 महादेव। शिव काशी में विश्वनाथ विराजे, नंदी ब्रह्मचारी, भोले नंदी ब्रह्मचारी। नित उठ दर्शन पावे, नित उठ भोग लगाव, महिमा अति न्यारी। ओम हर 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 महादेव। शिव त्रिगुण शिव जी की हार, जो कोई नर गावे, बोले प्रेम सहित गावे। कहत शिवानंद स्वामी, कहत हरि हर स्वामी, मन चित फल पावे। ओम हर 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 महादेव। ओम जय शिव ओमकारा, बोले हर शिव ओमकारा। मन रट शिव ओमकारा, शिव रहते मत वाला। शिव के ऊपर जलधारा, शिव पार्वती का प्यारा। जटाओं में गंगा विराजे, मस्तक पे चंद्रमा विसाजे, ओढ़त मृगशाला। ओम हर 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 महादेव। ओम हर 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 महादेव। जलेन शीतलीकरणम, ओह्दे बाद आरती दी जल घुमाई लैना। जलेन शीतलीकरणम हस्तो प्रक्षाल्य मंत्र पुष्पांजलि। हरि ओम। सारे दे दो फुल। हरि ओम। बिलपत्र भी दे दो थोड़े। हरि ओम। यज्ञेन यज्ञमयन्त देवास्तानि धर्माणि प्रथमान्या सन्नते हनाकं महिमानः सयन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ सुभगाय विद्महे कमलमालाय धीमहि तन्नो गौरी प्रचोदयात्। ॐ नवकुलाय विद्महे विश्वदन्ताय धीमहि तन्नो सर्पा प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्रीवन्तिकावकुलचम्पकपाटलाब्जै पुन्नागजादिकरवीलरसालपुष्पै बिल्वप्रभाय तुलसीदलमञ्जरीवे त्वम्बोजयामि जगदीश्वर मे प्रसीद। नानासुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्तो गृहाणां परमेश्वर। मंत्रपुष्पांजलिं समर्पयामि। ओह्दे बाद महाराज जी अद्धी परिक्रमा करनी। ओम जे तीर्थानि प्रचरन् त्रिशिखाहस्तानि खङ्गिणः तेखागुं सहस्रयोजने वदन् भानि तन्मसि प्रदक्षिणं समर्पयामि। प्रार्थयामि, भगवान के प्रार्थना करनी। वंदे देव उमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नकभूषणं मृगधरं वंदे पशूनां पते वंदे सूर्यशशङ्कवह्निनयन वंदे मुकुन्दं प्रियां वंदे भक्तजनाशयं च वरदं वंदे शिवं शङ्करं वंदे शिवं शङ्करं। कैलासराणां शिवचन्द्रमौलि फानेन्द्रमाथा मुगटं जलालि कारुण्यसिन्धो भवदुःखहारी तुझ बिन है शंभो मज कौन तारे तुझ बिन है शंभो मज कौन तारे। राविंदु धावा नल पूर्ण वाली स्वाति जनेत्री तिमिरोग जाली ब्राह्मण दिशा मदनातकारी तुझ बिन है शंभो मज कौन तारे तुझ बिन है शंभो मज कौन तारे। जटा विभूति ओट चंदनाचे कपाल माला प्रीत गौतमीची पंचाननंभी निभभात कारी तुझ बिन है शंभो मज कौन तारे तुझ बिन है शंभो मज कौन तारी। वैराग्य योगी शिवशूल पानी सदा समाधि निज बोध वाणी उमा निवासा त्रिपुरांतकारी तुझ बिन है शंभो मज कौन तारी तुझ बिन है शंभो मज कौन तारी। भवानी शंकराभ्याम नमः। प्रार्थना नमस्कारं समर्पयामि। क्षमा प्रार्थना महाराज जी भगवान अग्गे करनी कि भगवान साड़ी पूजा करने च कराने च ध्यान विच समग्री विच भाव विच किसी प्रकार की कोई त्रुटि रही हुआ है तो भगवान असें क्षमा करना, बोध बालक समझे क्षमा करना और इस पूजा की सार्थक करना भगवान। ओम आवाहनं न जानामि न जानामि तवार्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। यद्पूजितं मया देव परिपूर्णं तथास्तु मे। पापोऽहं पापकर्माहं पापात्मा पापसंभव। त्राहि मां पार्वतीनाथ सर्वपापो हरो भव, सर्वकष्ट हरो भव। जल छोड़ी ना महाराज जी। अनेन कृतेन पूजनेन पार्थेश्वर शिवलिंग पूजनेन यथा मिलितोपचारेण द्रव्येण समयानुसारेण पूजनेन षोडशोपचार विधिना पूजनेन प्रियंताम नमः। ओह्दे बाद महाराज जी इक ना इत्थै मिट्टी दा बनाइयै रक्खे दा होना चंडेश्वर भगवान शंकर दे इक भक्त होए न, उंदा पूजन करना। ओम चंडेश्वराय नमः। आदरपाद्यम ओह्दे बिच्चा ना लेइयै महाराज जी जेह्का जल भगवान शंकर गी चढ़े दा ना, ओह् सारी समग्री उसी गै चाढ़नी, भगवान शंकर दी गै चढ़ी दी जेह्ड़ी। ओम चंडेश्वराय नमः। पाद्रपाद्यं हस्तयोर्घ्यं मुखे आचमनीयं सर्वांगेषु स्नानीयं समर्पयामि। बिलपत्र होई गेआ, फल होई गेआ, नैवेद्य होई गेआ, ओह् चढ़ाई ओड़ना और प्रणाम करी ओड़ना। ओम ओजश्च नहीं, ओह्दे बिच्चा ना बिलपत्तर लेइयै महाराज जी ते होर जेह्का फल है, इक फल लेइयै चढ़ाई ओड़ना और प्रणाम करी ओड़ना। ओम ओजश्च मे स च मे आत्मा च मे तनुश्च मे शर्म च मे भर्मश्च मे गानिश्च मे स्त्रीणि च मे परुगुखि च मे शरीराणि च महाजुश्च मे जराश्च मे यज्ञेन कल्पन्तां नमस्कारं समर्पयामि। हून सारे चढ़ाई लो बिलपत्तर लेइयै, जि'नें जि'नें चढ़ाना ओह् चढ़ाई लो महाराज। नमो धुन्धुन्याय च अनन्याय च। शिवाय हर हर बोले नमः शिव जटाधराय शिव जटाधराय हर हर भोले नमः शिवाय। जटाधराय शिव जटाधराय हर हर भोले नमः शिवाय। ओम नमः शिवाय ओम नमः शिवाय हर हर भोले नमः शिवाय। शिव सोमेश्वराय शिव सोमेश्वराय हर हर भोले नमः शिवाय। सोमेश्वराय शिव सोमेश्वराय हर हर भोले नमः शिवाय। ओम नमः शिवाय ओम नमः शिवाय हर हर भोले नमः शिवाय। शिव रामेश्वराय शिव रामेश्वराय हर हर भोले नमः शिवाय। रामेश्वराय शिव रामेश्वराय हर हर भोले नमः शिवाय। ओम नमः शिवाय ओम नमः शिवाय हर हर भोले। नमः शिवाय। बोलिए शिव शंकर भगवान की जय, शिव शंकर के परिवार की जय, शिव शंकर के गणों की जय, शिव शंकर के भक्तों की जय, आज के नंद की ठाकुर जी महाराज की, लक्ष्मी नारायण भगवान की, बोलिए भाई सब संतन की, अपने अपने गुरुदेव महाराज की, अपने अपने माता पिता की, सत्य सनातन धर्म की, धर्म की अधर्म का, प्राणियों में विश्व का, गौ माता की, भारत माता की। ओम नमः पार्वती पते। हर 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 महादेव शिव शंभो। काल हर कंटक हर दुख हर दारिद्र हर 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 महादेव शिव शंभो। महाराज जी थोड़े चावल ले लेने हत्थ च, भगवान शंकर दा विसर्जन करी ना जी महाराज। ओम जान्तु देवगणा सर्वे पूजामादाय नाम किम् इष्टकाम सिद्धार्थं पुनरागमनाय च। गच्छ गच्छ सुरेश्रेष्ठं सुस्थाने परमेश्वर, यत्र ब्रह्मा देवो देव तत्र गच्छ हुताशन। थोड़ा जैसी प्रात लाई ना। ओह्दे बाद महाराज जी चंद्रमाई अर्घ देना। ओम इमं देवा सवदनगुं सुवदमं महते शत्राय महते ज्येष्ठाय महते जान राजा इंद्रसेन्द्रियाय इमं अपने आसन अग्गे जल छोड़ना, आसन दी वंदना करनी। ओम यस्या स्मृत्यात् नामोक्त्या तपो यज्ञाक्रियादिषु न्यूनं सम्पूर्णतं जाति सन्ध्यो वन्देतमच्युतं। त्रै बारी बोलना। ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः, ओम सांब सदा शिवाय नमः, ओम सांब सदा शिवाय नमः, ओम सांब सदा शिवा। चलो जी। नहीं महाराज, ਇਹਦੇ ਚ ਸ਼ਿਵ ਸ਼ਕਤੀ ਹੁੰਦਾ, ਇਹਦੇ ਚ ਵਿਸ਼ੇਸ਼ ਅਭਿਸ਼ੇਕ ਔਰ ਬਿਲ ਪੱਤਰ ਦਾ ਵੀ। ਸਾਲੀਗ੍ਰਾਮ। ਇਹ ਨਹੀਂ, ਸ਼ਾਲੀਗ੍ਰਾਮ ਕੱਢ ਲੈਂਦੇ, ਸ਼ਾਲੀਗ੍ਰਾਮ ਇਸ਼ਨਾਨ।